Please like and subscribe to Nisha's Classics and press the bell icon. ॐ नमः शिवाय। अस्य श्रीशिवकवचस्तोत्रमहामन्त्रस्य ऋषभयोगीश्वर ऋषिः अनुष्टुप् छन्दः श्रीसाम्ब सदाशिवो देवता। ॐ बीजं नमः शक्तिः शिवायेति कीलकं मम साम्ब सदाशिवप्रीत्यर्थे जपे विनियोगः। वज्रदंष्ट्रं त्रिनयनं कालकण्ठमरिन्दमं सहस्रकरमत्युग्रं वन्दे शम्भुम् उमापतिं। रुद्राक्षकङ्कनलसत्करदण्डयुग्मः पालान्तरालसितभस्मधृत त्रिपुण्ड्रः पञ्चाक्षरं परिपठनवरमन्त्रराजं ध्यायन् सदा पशुपतिं शरणं व्रजेथाः। अतः परं सर्वपुराणगुह्यं निःशेषपापौघहरं पवित्रं जयप्रदं सर्वविपत्प्रमोचनं वक्ष्यामि शैवं कवचं हितायते। ऋषभ उवाच नमस्कृत्य महादेवं विश्वव्यापीनमीश्वरं वक्षे शिवमयं वर्म सर्वरक्षाकरं नृणां। शुचो देशे समासीनो यथावत्कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छीवमव्ययम्। हृत्पुण्डरीकान्तरसन्निविष्टं स्वतेजसा व्याप्तनभोऽवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत् परानन्दमयं महेशं। ध्यानावधूताखिलकर्मबन्धश्चिरं चिदानन्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षाम्। मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे तन्नाम दिव्यं परमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थं। सर्वत्र मां रक्षतु विश्वमूर्तिर्ज्योतिर्मयानन्दघनश्चिदात्मा अनोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिभर्ति विश्वं पायात्स भूमेर्गिरिशोष्टमूर्तिः। योपां स्वरूपेण नृणां करोति सञ्जीवनं सोऽवतु मां जलेभ्यः। कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरिलीलः स कालरुद्रोऽवतु मां दवाग्नेर्वात्यादिभीतेरखिलाच्यतापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राचां स्थितो रक्षतु मामजस्त्रं। कुठारखेटाङ्कुशशूलढक्का कपालपाशाक्षगुणान्दधानः चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्यां। कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमालावरदाभयाङ्क त्रक्षश्चतुर्वक्त्रौरुप्रभावः सद्योऽधिजातोऽवतु मां प्रतीच्यां। वराक्षमालाभयटङ्कहस्तः सरोजकिञ्चल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीचां दिशि वामदेवः। वेदाभयेष्टाङ्कुशटङ्कपाशकपालढक्काक्षरशूलपाणिः शीतद्युतिपञ्चमुखोऽवतान्माम् ईशान ऊर्ध्वं परमप्रकाशः। मूर्धानमव्यान्मम चन्द्रमौलिर्भालं ममाव्यादथ भालनेत्रः। नेत्रे ममाव्याद्भगनेत्रहारी नासां सदा रक्षतु विश्वनाथः। पायाच्छ्रुति मे श्रुतिगीतकीर्तिः कपोलमव्यात् सततं कपाली। वक्त्रं सदा रक्षतु पञ्चवक्त्रो जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरीशोऽवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः। दोर्मूलमव्यान्मम धर्मबाहुर्वक्षस्थलं दक्षमखान्तको व्यात्। ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी।
हेरम्बतातो मम पातु नाभिं पायात् कटिन्धुर्जटिरीश्वरो मे पुरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरो व्यात् जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यात् सुरवन्द्यपादः महेश्वरः पातु दिनादियामे मां मध्ययामेवतु वामदेवः त्रिलोचनः पातु तृतीययामे वृषध्वजः पातु दिनान्त्ययामे पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम् अन्तस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिस्थितं मां तदन्तरे पातु पतिः पशूनां सदाशिवो रक्षतु मां समन्तात् तिष्ठन्तमव्याद्भुवनैकनाथः पायाद्व्रजन्तं प्रमथाधिनाथः वेदान्तवेद्योऽवतु मां निषण्णं मामव्यपातु शिवः शयानं मार्गेषु मां रक्षतु नीलकण्ठः शैलादिदुर्गेषु पुरत्रयारिः अरण्यवासादिमहाप्रवासे पायान् मृगव्याधौदारशक्तिः कल्पान्तकालोऽग्रपटु प्रकोपस्फुटाट्टहासोच्चलिताण्डकोशः घोरारिसेनार्णवदूर्निवार महाभयाद्रक्षतु वीरभद्रः पत्यश्वमातङ्गरथावरुतिनी सहस्रलक्षायुतकोटिभीषणम् अक्षोहिणीनां शतमाततायिनां छिन्द्यान् मृडो घोरक्षारधारया निहन्तु दस्युन् प्रलयानलार्चिर्ज्वलत्त्रिशूलं त्रिपुरान्तकस्य शार्दूलसिंहर्क्षव्रकादिहिंस्रान् सन्त्रासयत्वीशधनुपिनाकः दुःस्वप्नदुःशकुनदुर्गतिदौर्मनस्य दुर्भिक्षदुर्व्यसनदुस्सह दुर्यशांसि उत्पाततापविषभीतिमसद्ग्रहार्तिं व्याधिंश्च नाशयतु मे जगतामधीशाः ऋषभ उवाच इत्येतत्परं शैवं कवचं व्याहृतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां यः सदा धारयेन्मर्त्य शैवं कवचमुत्तमं न तस्य जायते कापि भयं शम्भोरनुग्रहात् क्षीणायुप्राप्तमृत्युर्वा महारोगहतोऽपि वा सद्यसुखमवाप्नोति दीर्घमायुश्च विन्दति सर्वदारिद्र्यशमनं सौमाङ्गल्यविवर्धनं यो धत्ते कवचं शैवं सदैवैरपि पूज्यते महापातकसङ्घातैर्मुच्यते चोपपातकै देहान्ते मुक्तिमाप्नोति शिववर्मानुभावतः त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमं धारयस्व मया दत्तं सद्यश्रेयो ह्यवाप्यसि श्रीसुतोवाच इत्युक्ता ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शङ्खं महारावं खड्गं च अरिनिषूदनं पुनश्च भस्मसम्मन्त्रं तदङ्गं परितो स्पृशत् गजानां षट्सहस्रस्य त्रिगुणस्य बलं ददौ भस्मप्रभावात् सम्प्राप्त बलेश्वर्यधृतिस्मृतिः स राजपुत्रशुशुभे शरदर्क इव श्रिया तमाह प्राञ्जलिं भूयः स योगी नृपनन्दनम् एष खड्गो मया दत्तस्तपो मन्त्रानुभावतः शीतधारमिमं खड्गं यस्मै दर्शयसे स्फुटं स सद्यो म्रियते शत्रु साक्षान् मृत्युरपि स्वयम् अस्य शङ्खस्य निर्ह्रादं ये शृण्वन्ति तवाहिताः ते मूर्छिता पतिष्यन्ति न्यत्तशस्त्रा विचेतना खड्गशङ्खा विमौ दिव्यो परसैन्यविनाशको आत्मसैन्यस्वपक्षाणां शौर्यतेजो विवर्धनो एतयोश्च प्रभावेन शैवेन कवचेन च द्विषट्सहस्रनागानां बलेन महतापि च भस्मधारणसामर्थ्याच्छत्रुसैन्यं विजेष्यसे प्राप्य सिंहासनं पित्रं गोप्तासि पृथिवीमिमां
इति भद्रायुषं सम्यगनुशास्य समातृकं ताभ्यां सम्पूजितस्सोऽथ योगिस्वैरगतिर्ययौ। इति श्रीस्कन्दमहापुराणे ब्रह्मोत्तरखण्डे शिवकवचप्रभाववर्णनं नाम 12 सम्पूर्णम्।